ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिर्हृतिवन्तोऽष्टूयमानोऽप्यगुणो विभुर्विजयतेतरान्। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र स्वरप्रकरणे समासस्वरप्रकरणमिति अवान्तरप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र पञ्चमः पाठः गतपाठः प्रवृत्तः। अस्मिन् पञ्चमे पाठे तत्र सर्वादौ विगतपाठे आरब्धस्य आशङ्काबाधनेदीयस्य सम्भावने इत्यस्य उदाहरणानि दृष्टानि। तत्र आदौ सम्भावनं नाम किमिति मूले उक्तम् अस्तित्वस्य अध्यवसायः। ततः गमनाशङ्कमस्ति, गमनबाधं, गमननेदीयः इति इमानि उदाहरणानि दृष्टानि। सर्वत्रापि पूर्वपदप्रकृतिस्वरः दृष्टः। ततः अर्थः उक्तः मूले गमनमाशङ्क्यते, आबाध्यते, निकटतरमिति वा सम्भाव्यते, सम्भावने किं परमनेदीयः इति प्रत्युदाहरणमपि दृष्टं। ततः अग्रिमं सूत्रं पठितं पूर्वे भूतपूर्वे इति। आढ्यः भूतपूर्वः आढ्यपूर्वः नाम तस्य अर्थः दृष्टः अस्माभिः। नाम भूतपूर्वे पूर्वशब्दे परे पूर्वपदं प्रकृतिस्वरं स्यात्। सम्यक्। आढ्यः भूतपूर्वः आढ्यपूर्वः, पूर्वशब्दः वृत्तिविषये भूतपूर्वे वर्तते इत्युक्तं। प्रत्युदाहरणं तु भूतपूर्वे किं परमपूर्वः, अत्र समासस्य इति अन्तोदात्तता एव भवति। ततः अग्रिमं सूत्रम् अस्माभिः पठितं सविधसनीडसमर्यादसवेशसदेशेषु सामीप्ये इति। सविधादिषु परेषु पूर्वं प्रकृत्या स्यात्, नाम पूर्वपदं यद्भवति तद् प्रकृतिभावं प्राप्नोति इति पठितं। ततः तत्र मद्रसविधं गान्धारसविधम् अथवा गान्धारसनीडम् अथवा गान्धारीसनीडमिति पाठभेदेन काश्मीरसमर्यादं, मद्रसवेशं, मद्रसदेशम् इमानि उदाहरणानि दृष्टानि। ततः सामीप्ये किम् इह मर्यादया सह मर्यादया समर्यादं क्षेत्रं चैत्रसमर्यादम्। अत्र सामीप्यार्थः नास्ति इति कृत्वा, नाम समर्यादशब्दस्य सामीप्यमिति अर्थः नास्ति इति कृत्वा तत्र पूर्वपदप्रकृतिस्वरः न भवति, परन्तु अन्तोदात्तस्वरः एव समासस्य इत्यनेन भवति इति पठितं। ततः सूत्रमग्रिमं पठितं विस्पष्टादीनि गुणवचनेषु इति। अस्य सूत्रस्य अर्थः दृष्टः। गुणवचनेषु परेषु विस्पष्टादीनि पूर्वपदानि प्रकृत्या स्युः, पूर्वपदप्रकृतिस्वरः भवति इति। विस्पष्टकटुकम् इति उदाहरणं पठितं। तत्र उक्तं विस्पष्टशब्दः गदरनन्तरः इत्याद्युदात्तः स्पष्टेति किं, परमलवणं, गुणेति किं, विस्पष्टब्राह्मणः। ततः विस्पष्ट नाम तत्र विस्पष्टादिगणे पठिताः शब्दाः अपि मूले ये उक्ताः ते पठिताः। तत्र विस्पष्टविचित्रव्यक्तसम्पन्नपण्डितकुशलचपलनिपुण एते शब्दाः पठिताः। व्याख्यायां पटु इति शब्दः अपि व्युत्पादितः दृष्टः। तदनन्तरम् अग्रिमं सूत्रं षज्ज्यावमकन् पापवत्सु भावे कर्मधारये इति पठितं। तस्य अर्थः मूले एव उक्तः। स्य ज्य कन् इत्यादेशपतिपापवाचिनि अवमश्चोत्तरपदे भाववाचि यत्पूर्वपदं भाववाचि यत्पूर्वपदं प्रकृत्या भवति, नाम तत्र तस्य प्रकृतिभावः भवति इति।
गमनश्रेष्ठं गमनज्यायः गमनावमं गमनकनिष्ठं गमनपापिष्ठम् इति क्रमशः उदाहरणानि यथा सूत्रापेक्षम् अस्माभिः विचारितानि। इदं सूत्रं पठ्यमानं वर्तते। अत्र दलकृत्यविचारः अग्रे द्रष्टव्यः वर्तते, व्याख्यायां कृताः। एतत् सूत्रसम्बद्धाः अन्येऽपि विचाराः द्रष्टव्याः वर्तन्ते। गतपाठस्य अन्ते व्याख्यायाः इमाः पङ्क्तयः आसन्। षज्यकनाम् आदेशानाम् उत्तरपदत्वासम्भवात् सामर्थ्यात् तद्वदुत्तरपदं गृह्यते इत्यादेशवतीति। ततः उक्तं व्याख्यात्र इष्ठेयसुनोः प्रशस्यस्य शः ज्य च युवाल्पयोः कनन्यदर्स्यां ततः गमनश्रेष्ठमित्यादि मयूरव्यञ्जकादित्वाद् राजदन्तादित्वाद्वा विशेषणस्य परनिपातः। नाम एवं रीत्या अत्र समासव्यवस्था द्रष्टव्या, परनिपातव्यवस्था च द्रष्टव्या सम्यक्। ततः पापिष्ठमिति विन्वतोर्लुकु इति एतावत्पर्यन्तः व्याख्याभागः च अस्माभिः गते पाठे पठितः। अयम् अस्माकं क्रमे पञ्चमः पाठः समासस्वरप्रकरणस्य आरब्धः अभूत्। अधुना तावत् अस्मत्क्रमे षष्ठोऽयं पाठः समासप्रकरणस्य आरब्धो भवति। तत्र षज्येति सूत्रे किमस्ति व्याख्याता अग्रे कथयन् इति विषयमादाय विचारं कुर्मः। कथयति उदाहरणे नपुंसके भावे क्तः। नाम अत्र उदाहरणानि यानि दत्तानि वर्तन्ते तत्र गमन इति शब्दे नपुंसके भावे क्तः नाम भावे क्तप्रत्ययः विहितः वर्तते। तथा वा ल्युट् चेति भावे ल्युट् नपुंसके भावे क्तः इति अनुवृत्तिसौकर्यार्थं तदुक्तं व्याख्यातर इति भाति। नपुंसके भावे च क्तः इति तु भवति, परन्तु प्रकृते ल्युडपि वर्तते। केन ल्युट् च इत्यनेन। तदन्तान्येतानि पूर्वपदानि लित्स्वरेण आद्युदात्तानि तदुक्तमेव। आम्, मूले इदानीं प्रथमं दलकृत्यं पश्यामः। श्रेत्यादिकिं गमनशोभनम् एवं खलु। प्रकृते कर्मधारयः अस्ति। अपि च भाववाची पूर्वपदमपि अस्ति। समासनिर्वाहः अपि यथा व्याख्यात्र उक्तः किं नाम मयूरव्यंसकादित्वात् वा राजदन्तादित्वात् वा विशेषणस्य परनिपातः भवति। नाम सर्वत्र पूर्वं गमनं चैतत् श्रेष्ठं च गमनं चैतत् ज्यायः च गमनं चैतत् अवमं च गमनं चैतत् कनिष्ठं च गमनं चैतत् पापिष्ठं च इति विग्रहेषु कर्मधारयः विशेषणं विशेषेण बहुलमित्यनेन वक्तव्यश्चेत् तर्हि विशेषणस्य पूर्वनिपातः भवेत् खलु इति चेत् तत्र कथयति मयूरव्यंसकादिगणे समासव्यवस्था एषा कर्मधारयसमासव्यवस्था यदि उच्येत तर्हि विशेषणस्य परनिपातः तद्गणे पाठसामर्थ्यात् भवितुमर्हति। अथवा राजदन्तादिगणे वा अन्तर्भावः कर्तव्यः। अथवा तृतीयः उपायः मया अत्र बुध्यते। विशेषणं विशेषेण बहुलम् इत्यत्र बहुलग्रहणसामर्थ्याद्वा तत्र समासव्यवस्था परनिपातादिव्यवस्था वा अत्र अवगन्तुं शक्या। कथञ्चिदपि बहवः प्रकाराः सन्ति। एवं खलु। आं, तर्हि प्रकृते गमनशोभनम् इत्यत्र परिगणितेषु षज्यादिषु नान्तर्भवति एवं शोभनशब्दः इति कृत्वा प्रकृते पूर्वपदप्रकृतिस्वरः न भवति, अपि तु समासस्य इति अन्तोदात्ततैव भवति इति भावः। सम्यक्। ततः अग्रे पृच्छति मूले भावे किं गम्यते अनेन इति गमनं श्रेयः गमनश्रेयः। प्रकृते करणे ल्युट् न तु भावे, अतः भाववाचकत्वं पूर्वपदस्य न भवति इति कृत्वा पूर्वपदप्रकृतिस्वरः गमनश्रेयः इत्यत्र न भवति, अपि तु
समासस्य इति अन्तोदात्तता एव भवति इति भावः। सम्यक्। व्याख्याता कथयति करणाधिकरणयोश्चेति करणे ल्युट्। सम्यक्, तावानेव विशेषः। ह्येति किं, केति किमिति कर्मधारयः इति किमर्थमित्यर्थः। ओहो, पश्यतु, तथा शार्ट्कट् माध्यमेन लाघवेन पृच्छति केति किं, तेन कदाचित् कनमपि अवगच्छेत्, परन्तु प्रत्युदाहरणेन स्पष्टता भवति। नाम कर्मधारयः इत्युक्तं खलु, तत् कुतः इति चेत्, नाम तत् कर्मधारयः तत्पुरुष एव खलु। अतः तत्पुरुषे तृतीये सूत्रात् तत्पुरुषे इति अनुवर्तते एव खलु। अतः कर्मधारय इति कुतः उच्यते इति चेत् तद् अत्र विचार्यते। षष्ठीसमासे मा भूत्, एवं खलु। षष्ठीसमासपक्षे इदं न भवेत् इति। गमनस्य श्रेष्ठं किमपि एवं रीत्या यदि तत्र विगृह्येत षष्ठीपरतया, तर्हि तत्र पूर्वपदप्रकृतिस्वरत्वं यथा न स्यात्, समासान्तस्वरः एव यथा स्यात् उदात्तः, तदर्थं प्रकृतकर्मधारये इति दलनिवेशः कृतः इति भावः। सम्यक्। तर्हि आम्, एतत् सूत्रगतः एतावानेव विशेषः भवति। इदानीम् अग्रिमं सूत्रं पठामः। मूले व्याख्यायाञ्च सूत्रं दृश्यते, कुमारश्च इत्यस्ति। सम्यक्। अत्र कुमारः इति प्रथमाविभक्तेः एकवचनान्तं पदं भवति, च इति अव्ययपदं भवति। तत्र आम्, सज्जावमकन् पापवत्सु कर्मधारये इत्यतः कर्मधारये इत्यनुवर्तते। नाम गतसूत्रादेव बहुव्रीहौ प्रकृत्या पूर्वपदम् इत्यतः प्रकृत्या पूर्वपदम् इति चानुवर्तते इति भावः। सम्यक्। अत एव मूले किम् उक्तवान्, कर्मधारये कोऽर्थः, व्याख्याता कथयति पश्यन्तु। कुमारशब्दः पूर्वपदं प्रकृतिस्वरं स्यात्। सम्यक् इत्यस्ति। तर्हि उत्तरपदत्वेन किमपि वा स्यात्, तन्नोक्तं वर्तते। कुमारशब्दः पूर्वपदं प्रकृतिस्वरत्वं भजते। कुमारशमण, व्याख्याता कथयति कुमारशमणेति। कुमारी श्रमण, कुमारशमण कर्मधारय, कुमारश्रमणादिभिः इति समासः। सम्यक् कथयति लिङ्गविशिष्टपरिभाषया कुमारीशब्दस्य समासे पुंवद्भावः। नाम कुमारश्रमणादिभिः इत्यनेन प्रकृते नाम पूर्वपदं कुमारी इति वर्तते, अतः कुमारश्रमणादिभिः इत्यनेन समासः न शक्यते। यतः कुमारशब्दः न कुमारी इति विग्रहे दृश्यते इति कृत्वा लिङ्गविशिष्टपरिभाषया प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणमिति अस्माभिः पूर्वं पठितं वर्तते। तया परिभाषया तत्र कुमारी कथयति इति शब्दस्य समासे पुंवदभावः, नाम समासे प्रकृते पुंवदभावः भवति इति भावः। पुंवत् कर्मधारय जातीयदेशीयेषु इति पुंवद्भावविधानं किञ्चन स्मरन् अस्मि। एवं खलु, कर्मधारय प्रसङ्गश्च अस्ति एव। तर्हि कुमार इत्येतस्य किमुक्तं, पूर्वपदप्रकृतिस्वरं भवेत्, पूर्वपदप्रकृतिस्वरः भवेत्। कथयति कुमारशब्दोऽन्तोदात्तः। कथं तद्व्याख्याता बोधयन्नस्ति सूक्ष्मतया पश्यन्तु। कुमारक्रीडायाम्, धातुरेव अस्ति, पचाद्यति चित्स्वरः, चितः इत्यनेन अन्तोदात्तता वा। तर्हि किं कथयति, अत्र कुमारश्रमणादिभिः इत्यस्यैव ग्रहणं प्रयोक्तत्वात् केचित्तु सर्वस्यैव कर्मधारयस्य ग्रहणमिच्छन्ति। तथा च कुमारब्राह्मण इति पूर्वपदप्रकृतिस्वरत्वं मतभेदेन भवति। अस्तु, मतभेदविचारः भिन्नः। मूले तु कुमारश्रमण इत्यत्र समासस्य इति अन्तोदात्तस्वरः यः प्राप्तः तस्य कुमारश्च इत्यनेन बाधः भवति, पूर्वपदप्रकृतिस्वरः एव भवति। ततः मकारात् परतः यः आकारः तस्य उदात्तादनुदात्तस्य स्वरितः इत्यनेन स्वरितविधानं, ततः स्वरितात् संहितायाम् अनुदात्तानाम् इत्यनेन तत्र
प्रचयः अवगन्तव्यः अर्थात् एकश्रुतिः भवति इति भावः। समीचीनं। ततः अस्मिन् सूत्रे एतावानेव अत्र विशेषः भवति। अधुना अग्रिमं सूत्रं पश्यामः। तत्र व्याख्याता अग्रिमं सूत्रं प्रति इङ्गितं करोति, कथयति आदिः। सम्यक्। मूले सूत्रं पश्यामश्चेत् तत्र सूत्रं भवति आदिः प्रत्ययेनसि इति। आदिः षष्ठ्यर्थे प्रथमा, आदिरिति षष्ठ्यर्थे प्रथमा व्याख्याता कथयति। प्रथमा अस्ति परन्तु षष्ठ्यर्थे सा प्रथमा व्यत्ययादिना लभ्यते। कुमारश्च इत्यतः कुमारः इति अनुवर्तते। सज्जामोकन् पापवत्सु भावे कर्मधारये इत्यतः कर्मधारये इति लभ्यते। बहुव्रीहौ प्रकृत्या पूर्वपदम् इत्यतः प्रकृत्या पूर्वपदम् इत्येतत् पदद्वयं च अनुवर्तते। समीचीनम्। व्याख्याता अग्रे कथयति पूर्वत्र कुमारशब्दस्य प्रकृतिभावेन यः स्वरः प्राप्तः सोऽत्र आदेर्भवति इति सूत्रार्थः। एवं स्थिते फलितमाह कुमारस्य आदिरुदात्तः स्यादिति इति पश्यन्तु मौल्ये। कुमारस्य आदिः उदात्तः प्रत्ययेनसि परे। प्रत्ययनस् इति शब्दे परतः कर्मधारये। सम्यक् इति अस्ति न। तदेव कुमारश्च इत्यत्र अन्तोदात्तता कथमस्ति? तत्र पूर्वसूत्रेण अन्तोदात्तता प्राप्ता खलु वा न वा? सा न भवेत्, परन्तु प्रत्ययनसि शब्दे परतः आदिरुदात्तता एव भवेत्। तदर्थमिदं सूत्रं वर्तते इति भावः। तत्र व्याख्याता स्पष्टमुक्तं खलु पूर्वत्र कुमारशब्दस्य प्रकृतिभावेन यः स्वरः प्राप्तः। तत्र प्रकृतिभावेन स्वरः नाम अन्तोदात्तता एव भवति खलु। अतः यतः उक्तं कुमारशब्दः अन्तोदात्तः इति उक्तं खलु पूर्वं, तथा न अत्र आदिरुदात्तः भवेत्। तस्यैव पूर्वपदप्रवृत्तिस्वरत्वेन ततः शेषनिघातः स्यात् इति भावः। प्रतिगतं एवं प्रत्ययेनसि इति इत्येतस्य व्युत्पत्तिः उच्यते। प्रतिगतं येनः अस्य इति प्रत्ययनाः, प्रत्ययनस्य शब्दः भवति। प्रत्ययनाः, प्रत्ययनसौ, प्रत्ययनसः इत्येवं रीत्या रूपाणि अवगन्तव्यानि। तत्र प्रकृते यदि वयम् एनस् इति शब्दस्य अर्थं जानीमः तदा प्रत्ययनाः इत्येतस्यापि अर्थः ज्ञातुं शक्यते। एनस् इति शब्दस्य अर्थः भवति पापं। सम्यक्। तर्हि प्रतिगतं वर्तते यस्य पापं सः प्रत्ययनाः भवति। कुमारप्रत्ययनाः, कुमारश्चासौ प्रत्ययनाः च इति विग्रहे कर्मधारये कृते। ततः परं कुमारश्च इत्यनेन रेफात् परतः विद्यमानस्य अकारस्य अन्तोदात्तता या प्राप्ता सा न भवति, परन्तु ककारात् पूर्वं ककारात् परतः विद्यमानः यः उकारः वर्तते तस्य एव प्रकृते उदात्तत्वं, तस्य सः उदात्तः भवति। ततः स्वरसञ्चारः नाम शेषनिघातः अनुदात्तं पदमेकवर्जं स्वरितासंहितायाम् अनुदात्तानां क्षन्तव्यः उदात्ताद् अनुदात्तस्य स्वरितः इति स्वरितासंहितायाम् अनुदात्तानाम् इति च तत्र स्वरसञ्चारः अस्माभिः भवति अवगन्तव्यः। समीचीनम् इति वर्तते अत्र विशेषः। अग्रिमसूत्रं प्रति व्याख्याता इङ्गितं करोति, कथयति पूगेषु मूले। तत्र समग्रं सूत्रं पश्यामश्चेत् पूगेष्वन्यतरस्याम् इति भवति सूत्रं। सम्यक्। तर्हि अत्र तदेव कुमारश्च आदौ पदच्छेदं पश्यामः। पूगेषु इति सप्तमीविभक्तेः बहुवचनान्तं वर्तते। अन्यतरस्याम् इति विभक्तिप्रतिरूपकम् अव्ययं वर्तते। तत्र नाम कुमारश्च इत्यतः कुमारः इत्यनुवर्तते। आदिः प्रत्ययनसि इत्यतः आदिः इत्यनुवर्तते।
शज्यावमकन्पापवत्सु कर्मधारये शज्यावमकन्पापवत्सु भावे कर्मधारये इति खलु। तस्मात् सूत्रात् कर्मधारये इत्यनुवर्तते। ततश्च बहुव्रीहौ प्रकृत्या पूर्वपदमित्यतः पूर्वपदमेव इति अनुवर्तते। एवं खलु। प्रकृत्या इत्येतस्य प्रकृतिभावः नाम स एव तत्र ग्राह्यः इति चिन्तयेत्। एवं किल। तद् समासान्तः यः प्राप्तः भवति तस्य तु बाधः अत्र अवगन्तव्यः एव, सम्यक् इति अस्ति। परन्तु कुमारश्च इति यदुक्तं तस्यापि बाधः गतसूत्रेण उक्तः, तादृश एव बाधः अत्र उच्यमानः वर्तते। मूले कथयति पूगाः गुणास्तेषु उक्तं वा, नाम पूगाः गुणाः भवन्ति इति। अतः प्रकृतपूगशब्देन गुणवाचकाः शब्दाः गृह्यन्ते। पूगः गुणः न गणाः, क्षन्तव्यः, एवं खलु। अतः गणवाचकाः शब्दाः प्रकृते ग्राह्याः। बहुवचन निर्देशे हेतुः किं, हेतुः कः इति तु पश्यामः। व्याख्याता सूत्रार्थं कथयति गणवाचिन्युत्तरपदे कर्मधारये कुमारस्य आदृदात्तो वा विकल्पेन आदृदात्तता भवति इति भावः। तर्हि ज्ञास्यते गणवाचक नाम बहुवचनेन पूगेषु इति कुतः उक्तं। कुमारचातकाः इति वर्तते उदाहरणं। व्याख्याता कथयति चातकादयः पूगशब्दाः तेभ्यः पूगाञ्ञो ग्रामणि पूर्वात् ञः नाम ञः इति प्रत्ययः भवति। तस्य तद्राजस्य बहुश्रुतेनैव स्त्रियामिति लुकु, सम्यक् चातक इत्येव अवशिष्यते। सम्यक्। ततः प्रकृते उक्तं वा स्यात्, नाम इतः पूर्वं यदुक्तं तद् विकल्पेन भवति। आदिः उदात्तः भवति इत्युक्तं खलु, तन्न भवति इति भावः। अतः प्रकृते नाम तद् विकल्पेन भवति इति भावः। अतः एकस्मिन् पक्षे ककारात् परतः विद्यमानः अकारः उदात्तः भवति, पक्षे कुमारश्च इत्यनेन रेफात् परतः विद्यमानः अकारः उदात्तः भवति, एवं खलु। एतदुदात्तद्वयं पर्यायेण गृहीत्वा ततः स्वरसञ्चारः, नाम उदात्तादनुदात्तस्य स्वरितः स्वरितात् संहितायाम् अनुदात्तानाम् इति भावः। सम्यक्। अग्रे किं कथयति कुमारजीमूताः इति कथयति। खलु पूगवाचकः एव अयमपि शब्दः वर्तते, अथवा इदमपि शब्दान्तरं वर्तते, समूहवाचकत्वं भजते। अतः प्रकृते कुमार इति शब्दस्य विकल्पेन आदिरुदात्तत्वं भवति इति विशेषः। विकल्पेन भवति, अतः एकस्मिन् पक्षे आदिरुदात्तता, अपरस्मिन् पक्षे अन्तोदात्तता, ततः यथा यथं शेषनिघातः स्वरितविधानम् अपि च एतद् शेषनिघातः स्वरितविधानं च अवगन्तव्यम् इति भावः। सम्यक्। अपि च कथयन्नस्ति आद्युदात्तत्वाभावे कुमारश्च इत्येव भवति, नाम अन्तोदात्तता इत्येव भवति, तच्च उच्यमानमस्ति एव। तदेव व्याख्याता अत्र कथयति कुमारश्च इत्येव भवति। तत्र प्रतिपदोक्तग्रहणपक्षे समासान्तोदात्तत्वं नाम लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम् इति कृत्वा समासान्तस्य उदात्तत्वम् इति कथयति एषः। पूर्वं मया तु किमुक्तं न, परन्तु मूले स्पष्टम् उच्यमानमस्ति कुमारश्च इत्येव भवति। तर्हि प्रतिपदोक्तग्रहणपक्षे एतत् पक्षान्तरं तर्हि नाम प्रतिपदोक्तपक्षत्वम् आदाय समासान्त एकवारं नागेशः द्रष्टव्यः किं कथयति। प्रतिपदोक्तग्रहणपक्षे समासान्तोदात्तत्वं बोध्यम् इति। तर्हि प्रतिपदोक्तपक्षः यत्र नाश्रीयते तर्हि तु दीक्षितानुसारम् आद्युदात्तत्वाभावे कुमारश्च इत्येव भवति। कुमारश्च इत्यनेन तर्हि अन्तोदात्तता विधीयते खलु।
तथा चेत् समासस्य इत्यनेन अन्तोदात्तता अत्र दीक्षितमते नास्ति वा इत्यपि ध्वनिः उत्तिष्ठति। अथवा प्रतिपदोक्तपक्षः वैकल्पिकः वा इत्यपि द्रष्टव्यः। प्रतिपदोक्तपक्षः भावपक्षः यः वर्तते तत्र नाम कुमार इति शब्दस्य एव अन्तोदात्तता भवति, न तु समासस्य अन्तोदात्तता भवति इति वा इति एते अत्र प्रश्नाः सन्ति, जिज्ञासाः सन्ति, यासाम् अनुसन्धानम् अथवा उपशमनं वयम् उद्ग्रन्थेषु महाभाष्यादिषु इतोपि विस्तरेण चिन्तनेन कर्तुं शक्नुमः। दीक्षितस्य अभिप्रायस्तु स्पष्टः ज्ञायते एव मूले। सम्यक्, अस्तु। इदानीम् अग्रिमसूत्रस्य उदाहरणात् आरम्भं कुर्वन् अस्ति व्याख्याता। वयं तु अग्रिमं सूत्रं पठामः आदौ। मूले सूत्रं दृश्यते, इगन्तकालकपालभगालशरावेषु द्विगौ इति अस्ति। सम्यक्। तत्र पदपरिचयः आदौ प्राप्तव्यः। इगन्तकालकपालभगालशरावेषु इति सप्तमी विभक्तेः बहुवचनान्तं पदं भवति। द्विगौ इत्यपि द्विगौ इति सप्तमी विभक्तेः एकवचनान्तं भवति। बहुव्रीहौ प्रकृत्या पूर्वपदम् इत्यतः प्रकृत्या पूर्वपदम् इति च वर्तते। सम्यक्। प्रकृते वयं जानीमः, द्विगुसमासपरिचयं वयम् आवाहामः। किञ्च तत्पुरुषस्य एव भेदविशेषः अयं वर्तते इत्यपि वयं जानीमः। परन्तु द्विगुग्रहणसामर्थ्यात् कर्मधारयः इति पदं निवृत्तं भवति, तत्पुरुषे कर्मधारये इति पदं निवृत्तं भवति, तत्पुरुषे इति पदमपि निवृत्तं भवति। द्विगुविषये एव अयं विशेषः उच्यते। इगन्त इत्येतस्य विग्रहः सरलः एव। इक् अन्ते यस्य सः इगन्तः, इगन्तश्च कालश्च कपालश्च भगालश्च शरावश्च एतेषाम् इतरेतरयोगद्वन्द्वः प्रकृते उच्यते। सम्यक्। शेषपूरणेन सूत्रार्थः उक्तः। येषु परेषु पूर्वं प्रकृत्या, वस्तुतः शेषपूरणेन न लाघवेन सूत्रार्थः उक्तः इति वक्तव्यम्। समीचीनम्। नाम एते इगन्तादयः ये सन्ति, येषु परतः पूर्वपदं यद् भवति तत् प्रकृत्या भवति। एवम् उदाहरणानि पश्यामः। पञ्चारत्नयः प्रमाणम् अस्य इति पञ्चारत्निः इति कथयति। व्याख्याता कथयति, पञ्चारत्नयः प्रमाणम् अस्य इति तद्धितार्थे द्विगुः खलु। तद्धितार्थोत्तरपदसमाहारे च इति भावः। प्रमाणो लो द्विगोर्नित्यम् इति मात्रचः लुग्, नाम मात्रचित् प्रत्यये विवक्षिते प्रकृते तद्धितार्थे द्विगुः भवति। तस्य मात्रचः पुनः नाम मात्रच आगच्छति, तस्य प्रमाणे लो द्विगुर्नित्यम् इत्यनेन लुग् भवति इति भावः। समीचीनं। तर्हि प्रकृते पञ्चन रत्निः, नाम पञ्चनरत्नि इति शब्दद्वयं, नाम अत्र द्विगुसमासः वर्तते। पञ्चन् इत्यत्र नकारस्य लोपः भवति, लोपः प्रातिपदिकान्तस्य, तदनन्तरम् एकादेशः भवति। सम्यक्। अतः प्रकृते पूर्वपदप्रकृतिस्वरत्वम् इत्युक्तं खलु। तर्हि पूर्वपदस्य स्वरः कः इति चेत् कनिन् प्रत्ययान्तः पञ्चन् इति शब्दः भवति। अतः नृसङ्ख्यायाः इत्यनेन आद्युदात्तता भवति। फिट्सूत्रम् अस्माभिः पूर्वं पठितं वर्तते एव, अतः तत्रापि अवधानं कर्तव्यम्। अतः पकारात् परतः अकारः आद्युदात्तः भवति, ततः शेषनिघातः, ततः उदात्तादनुदात्तस्य स्वरितः इति भवति, ततः स्वरितात् संहितायाम् अनुदात्तानाम् इति च तत्र प्रवर्तते। अग्रे व्याख्याता किं कथयति इति पश्यामः। पञ्चारत्निः इत्यत्र तु विचारः कृतः। पञ्चसु कपालेषु संस्कृतः, पञ्चसु भगालेषु संस्कृतः। अन्यानि उदाहरणानि अपि कथयन् अस्ति। यतः मूले तु दशमासान् भूतः दशमास्यः, पञ्चमासान् भूतः
पञ्चमास्यः एवं खलु। तर्हि मूले दशमास्यः पञ्चमास्यः इति यद् उदाहृतं तेषु इगन्तस्य उदाहरणं तु अस्माभिः दृष्टं खलु पञ्चरत्नी इति। आम्, कालवाचकस्य इदम् उदाहरणम् उच्यमानं वर्तते किं मूले एवं खलु। ततः कपालादिभ्यः उदाहरणं व्याख्यात्रा उच्यमानम् अस्ति इति अत्र न विस्मर्तव्यम्। अस्तु, तर्हि अत्र कालवाचकस्य नाम कालवाचकत्वेन नाम कालवाचकपरपदत्वेन अत्र समग्रस्य पदस्य व्यवस्थामपि कथयति एषः। आदौ विग्रहम् उक्तवान् खलु, उदाहरणमपि उक्तवान्। दशमासान् भूतः दशमास्यः, पञ्चमासान् भूतः पञ्चमास्यः, तमधिष्ठ इति कारे इत्यधिकारे द्विगोर्यपू इति। तमधीष्टे भृतो भूतो भावी इति पूर्वं पठितं। तत्र द्विगोर्यप इति नाम प्रकृते पञ्चनमास एवं खलु। दशनमास इत्यनयोः द्विगुसमासः भवति। ततः प्रकृते द्विग्वन्तात् प्रकृते यप प्रत्ययः भवति एवं खलु। यस्य इत्यनेन अकारलोपः भवति। पञ्चमास्य इति दशमास्य इति च तत्र भवति। सम्यक् इति अस्ति विशेषः। अतः प्रकृते दशमास्यः पञ्चमास्यः इति उदाहरणं सिद्ध्यति। तदेव प्रकृते किम् अत्रापि तदेव नाम पञ्चन् इत्येतस्य फिट् स्वरत्वेन अस्माभिः नस्सङ्ख्यायाम् इत्यनेन आद्युदात्तता भवति इत्युक्तं खलु। अतः अत्रापि तदेव समासस्य इति अन्तोदात्तता प्राप्ता भवति। परन्तु पूर्वपदप्रकृतिस्वरेण प्रकृते नाम पूर्वपदप्रकृतिस्वरः प्रकृते इगन्तकाल इत्यादि सूत्रेण भवति। ततः उदात्तादनुदात्तस्य स्वरितासंहितायाम् अनुदात्तानाम् इति एषा व्यवस्था अत्र भवति इति भावः। सम्यक्। ततः अग्रे कपालभगालशराव इति इमानि उदाहरणानि कथयन् अस्ति। कथितानि सन्ति मूले। कपाले परतः पञ्चकपालः, भगाले परतः पञ्चभगालः, शरावे परतः पञ्चशरावः। तस्य विग्रहान् व्याख्याता कथयन् अस्ति। पश्यन्तु, पञ्चकपालेषु संस्कृतः, पञ्चभगालेषु संस्कृतः, पञ्चसु शरावेषु उद्धृतः, पञ्चकपालः पञ्चभगालः पञ्चशरावः, तद्धितार्थे द्विगुः नाम प्रकृते तद्धितार्थे द्विगुः भवति। द्विगोर्लुगनपत्ये इति अणो लुक् नाम संस्कृतं भक्षाः इत्येतस्मिन् अर्थे अथवा तत्रोद्धृतममत्रेभ्यः इत्येतस्मिन् अर्थे च तत्र अण् यः प्राप्तः भवति तस्य अणः प्रकृते द्विगोर्लुगनपत्ये इत्यनेन लुग् भवति इति भावः। सम्यक् इति अस्ति अत्रत्यः विषयः। तत्र मूले साक्षात् वदन्नपि अस्ति किं फी अर्थात् फिट् सूत्रं नस्सङ्ख्यायाः इति पञ्चशब्दः इति पञ्चञ्शब्दः आद्युदात्तः नाम पञ्चन् इति शब्दः आद्युदात्तः भवति इति भावः। सम्यक्। अतः सर्वत्रापि आद्युदात्तता तदेव पूर्वपदप्रकृतिस्वरः ततः स्वरसञ्चारः च अत्र अवगन्तव्यः। नाम तदेव उदात्तात् अनुदात्तस्य स्वरितः स्वरितात् संहितायाम् अनुदात्तानाम् इति व्यवस्था अवगन्तव्या। ततः अग्रे इगन्तादिषु किं प्रत्युदाह्रियते नाम इगन्तादयः यदि न सन्ति परतः तदा किं पञ्चाश्वः इति वर्तते। व्याख्याता तु पञ्चाश्वा इति कथिना पञ्चाश्वः इत्येव स्यात्। सः लेखने दोषः स्यात्। यथा विग्रहः तथा दर्श्यमानः अस्ति खलु अग्रकः। पञ्चभिः अश्वैः क्रीतः पञ्चाश्वः आर्हियष्ठक् तस्य अध्यर्धपूर्वदिगोर्वसंज्ञायाम् इत्यनेन लुक् भवति। अतः पञ्चाश्व इत्येव भवति। अत्र इगन्तादिषु कोऽपि परतः नास्ति। अश्वशब्दः अस्ति। स न तु इगन्तः न च कालवाचकः न च कपालः न च भगालः न च शरावः। सम्यक् इति अस्मिन् तलकृत्यविशेषः भवति। अग्रे कथयति द्विगौ किं परमारत्निः प्रकृते द्विगुः नास्ति। प्रकृते कर्मधारयः अस्ति। अतः कृत्वा पूर्वपदप्रकृतिस्वरः न भवति परन्तु अन्त्यः समासान्तस्वरः एव भवति। गत उदाहरणेपि तथैव पञ्चाश्व इत्यत्र समासान्तस्वरः एव भवति इति भावः। समीचीनम् इति
एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रमधुना पठामः। व्याख्याता मूलसूत्रं प्रति इङ्गितं करोति। बहु मूले अस्ति बह्वन्यतरस्याम् इति। बहु इति प्रथमाविभक्तेः एकवचनान्तं भवति नपुंसकलिङ्गे। अन्यतरस्याम् इति विभक्तिप्रतिरूपकम् अव्ययं भवति, सप्तमी विभक्तिप्रतिरूपकम्। इगन्तकालकपालभगालशरावेषु इत्यतः द्विगौ इत्यनुवर्तते। नैव, समग्रमपि समग्रमपि सूत्रमेतद् अत्र लभ्यते। बहुव्रीहौ प्रकृत्या पूर्वपदमित्यतः प्रकृत्या पूर्वपदम् इति च अनुवर्तते। मूले कथयति बहुशब्दस्तथा वा, नाम यथा पूर्वम् इगन्तादिसूत्रे यान्यानि निमित्तानि उक्तानि तत्र बहुशब्दः यः वर्तते सः विकल्पेन, नाम वा इत्युक्तं खलु, नाम विकल्पेन तस्य पूर्वपदप्रकृतिस्वरत्वं भवति इति व्याख्याता कथयति। बहुशब्दः पूर्वपदं प्रकृतिस्वरं वा इगन्तादिषु परेषु द्विगौ इति। सम्यक्। पूर्वेण नित्ये प्राप्ते विकल्पः, पूर्वेण नित्यप्राप्ते अयं विकल्पः उच्यते। सम्यक्। तर्हि किं बहुरत्निः, बहुमास्यः, एवं खलु। इगन्तपरे बहुरत्निः, कालवाचके परे बहुमास्यः, तदेव तत्र सिद्धिः पूर्वदेव किं तमधीष्टे इति अधिकारे द्विगोर्यप्। बहुकपालः, ततः बहुबकालः, बहुशरावः इत्यपि स्यात् खलु। अग्रे गति बहुशब्दोऽन्तोदात्तः व्याख्याता गति बहुशब्दोऽन्तोदात्त इति बङ्हि वृद्धौ अस्मात् लङ्घिबङ्ह्योर्नलोपश्च इति कुप्रत्ययः प्रत्ययस्वरेण अन्तोदात्तः इति भवति। सम्यक् इत्यस्ति। कथयति तस्य, मूले कथयति बहुशब्दः अन्तोदात्तः, तस्य यणि सति उदात्तस्वरितयोः यणः स्वरितोऽनुदात्तस्य एवमस्ति खलु। उदात्तस्थाने स्वरितस्थाने च यः यण ततः परस्य अनुदात्तस्य स्वरितः स्यात्, तद् स्मारयति। पूर्वं पठितां व्यवस्थां स्मारयन्नस्ति। उदात्तस्वरितोः इति भवति, नाम अनुदात्तस्य स्वरितः भवति, नाम यणः परतः विद्यमानस्य अनुदात्तस्य स्वरितः भवति। अनुदात्तस्य प्रकृते शेषनिघातेन लभ्यते इति वयं जानीमः। एवं खलु। प्रत्ययस्वरेण अन्तोदात्तः बहुशब्दः, अतः हकारात् परतः यः उकारः वर्तते सः अत्र अन्तोदात्ततां प्राप्नोति। ततः शेषनिघातः, ततः अग्रे स्वरसञ्चारः अवगन्तव्यः, यः मूले उक्तः एव। व्याख्याता कथित पक्षे समासान्तोदात्तत्वम् अन्यतरस्याम् इत्युक्तं खलु। अतः पक्षे समासस्य इत्यनेन अन्तोदात्तत्वं भवति इति भावः। ततः अग्रे कथयति पूर्ववद् विग्रहप्रत्ययलुक् प्रत्युदाहरणानि योजनीयानि। सम्यक्। नाम अत्रापि तथैव प्रत्युदाहरणानि सम्भवन्ति इति भावः। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अवगता खलु पङ्क्तिः। नाम पूर्ववद् विग्रहः, नाम उदाहरणानां विग्रहः, प्रत्ययलुक्, एवं खलु। विन्मतोर्लुक् इत्यादिकम् इत्यादि अपि च प्रत्युदाहरणानि यानि सन्ति तानि प्रत्युदाहरणानि अत्रापि अवगन्तव्यानि, योजनीयानि इति। सम्यक्। ततः अग्रिमं सूत्रं पठनीयं। व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं करोति। कथयति दिष्टि, मूले पश्यामश्चेत् दिष्टिवितस्त्योश्च इति भवति सूत्रम्। तत्र दिष्टिवितस्त्योः इति सप्तमी विभक्तेः द्विवचनान्तं वर्तते। च इति अव्ययपदं वर्तते। सम्यक्। बह्वन्यतरस्याम् इत्यतः अन्यतरस्याम् इत्यनुवर्तते। इगन्तकालकपालभगालशरावेषु द्विगौ इत्यतः द्विगौ इत्यनुवर्तते। बहुव्रीहौ प्रकृत्या पूर्वपदम् इत्यतः प्रकृत्या पूर्वपदम् इति च अनुवर्तते। सम्यक्।
इत्यस्ति। अग्रे सूत्रार्थः द्रष्टव्यः। मूले पश्यन्तु, दिष्टश्च वितस्तिश्च इति खलु विग्रहः क्रियते। दिष्टिवितस्ति तयोः, दिष्टिवितस्त्योः तद् कथयति एतयोः परतः, नाम दिष्टि इति शब्दे परतः, वितस्ति इति शब्दे च परतः पूर्वपदं प्रकृत्या, नाम तत्र पूर्वपदप्रकृतिस्वरः भवति वा विकल्पेन क्व द्विगौ इत्यस्ति। यतः इगन्तकाल इत्यादि सूत्रात् द्विगौ, सत्यं सत्यं, तस्मात् द्विगौ इति स्वीकृतम्। आम्, सूत्रार्थः ज्ञातः। उदाहरणद्वयं तत्र मूले पञ्चदिष्टिः पञ्चवितस्तिः इत्युक्तं। तर्हि प्रकृते उभयत्रापि समासस्य इति अन्तोदात्तता प्राप्ता, परन्तु प्रकृते पञ्चनिति आद्युदात्ततां भजते खलु, नृस्सङ्ख्यायाः इत्युक्तमेव खलु, इति पञ्चञ्छब्दः आद्युदात्तः इत्युक्तं खलु। अतः सः प्रकृत्या तिष्ठति, ततः शेषनिघातः, ततः उदात्तादनुदात्तस्य स्वरितः, स्वरितासंहितायाम् अनुदात्तानाम् इति व्यवस्था अवगन्तव्या। व्याख्याता अत्र किं कथयन्नस्ति इत्यपि पश्यामः। दिष्टिवितस्ति प्रमाणे तेन अत्र मात्र च लुकु, नाम मात्र च शब्दः, मात्र च इति प्रत्ययः प्रमाणार्थे विहितः भवति। दिष्टिः प्रमाणम् अस्य, वितस्तिः प्रमाणम् अस्य। अत्रापि पक्षे अन्तोदात्तत्वं बोध्यं, नाम विकल्पेन खलु एषा व्यवस्था। अतः पक्षे यत्र पूर्वपदप्रकृतिस्वरः न भवति तत्र अन्तोदात्तता भवति इति भावः। पञ्चदिष्टिः पञ्चवितस्तिः इति विशेषः। सम्यक्। इदानीम् अग्रिमं सूत्रं पश्यामः। तत्र व्याख्याता कथयति सप्तमी ण्यन्त इति मूले आदौ सूत्रं पश्यामः। सप्तमी सिद्धशुष्कपक्वबन्धेष्वकालात् इति। सप्तमी इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। सिद्धशुष्कपक्वबन्धेषु इति सप्तमी विभक्तेः बहुवचनान्तं भवति। अकालात् इति पञ्चमी विभक्तेः एकवचनान्तं भवति। सिद्धश्च शुष्कश्च पक्वश्च बन्धश्च, सिद्धशुष्कपक्वबन्धाः, तेषु सिद्धशुष्कपक्वबन्धेषु इतरेतरयोगद्वन्द्वः भवति। नकालः अकालः, तस्मात् अकालात् इति नञ्तत्पुरुषः च अत्र भवति। सम्यक्। बहुव्रीहौ प्रकृत्या पूर्वपदम् इत्यतः प्रकृत्या पूर्वपदम् इति अनुवर्तते। समीचीनं। कः सूत्रार्थः? मूले सूत्रार्थ उच्यते। अकालवाची सप्तम्यन्तं प्रकृत्या सिद्धादिषु, नाम सिद्धादयः शब्दाः अत्र परिगणिताः वर्तन्ते, तेषु परतः अकालवाचकं यत् सप्तम्यन्तं वर्तते तत् प्रकृत्या तिष्ठति। साङ्काश्यसिद्धः इति। साङ्काश्येति ण्यन्तः मूले उक्तं खलु, तत्र कथि उञ्छणकठजलसेन उञ्छणकठजलसेन ढञ् इत्यादि सूत्रं पठितं खलु, दीर्घं सुदीर्घं सूत्रं चातुरर्थिकप्रकरणे इति स्मरामि। तत्र सङ्काशादिभ्यः ण्यप् उक्तः, अतः ण्यप् प्रत्ययान्तः वर्तते। सम्यक्। तर्हि अत्र वस्तुतः साङ्काश्यकाम्पील्यनासिक्यदार्वाघाटानाम् इति पूर्वं सूत्रं पठितं खलु, तेन पर्यायेण अस्य सर्वस्यापि उदात्तता भवति। सम्यक्। आद्युदात्तता, मध्योदात्तता, अन्तोदात्तता इत्यादिकम्। अतः तत् उदात्तमादाय तम् अचम् उदात्तं गृहीत्वा पूर्वपदप्रकृतिस्वरः सह भविष्यति, ततः शेषनिघातः, उदात्तादनुदात्तस्य स्वरितः, स्वरितासंहितायाम् अनुदात्तानाम् इत्येते च विधयः अत्र प्रवृत्ताः भविष्यन्ति। समीचीनम्। इति अस्ति अत्र विशेषः।
ततः तदेव साङ्काश्यसिद्धः इत्यत्र सिद्धशब्दः परतः वर्तते इति कृत्वा पूर्वपदप्रकृतिस्वरत्वं भवति इति भावः। शुष्कशब्दपरतः उदाहरणं दीयते आतपशुष्कः। तत्र शुष्कशब्दे परतः आतप इति शब्दः वर्तते खलु। आम्, सः कीदृशः शब्दः नाम तत्र कः स्वरः भवति इति ज्ञेयं। पूर्वं फिट्सूत्रं पठितं पान्तानां गुरुवादीनाम् इत्यनेन मध्योदात्तता वर्तते कस्य आतपशुष्कस्य। न लिखितवान्, लेखनीयं वस्तुतः केन मूलकारेण अथवा व्याख्यायां। यद्यपि पठितं परन्तु स्मरणाय किञ्चित् योग्यं भवति। यद्यपि अस्माभिः पूर्वं पठितम् अस्माभिरेव स्मर्तव्यं, तथापि टीकान्तरस्य आश्रयेण इदम् उच्यमानं वर्तते। पान्तानां गुरुवादिनाम् इत्यनेन मध्योदात्तता भवति। शुष्कशब्दः परतः भवति, समासस्य इति अन्तोदात्तता प्राप्ता, परन्तु प्रकृतसूत्रेण पूर्वपदप्रकृतिस्वरः भवति। तकारात् परतः यः अकारः वर्तते सः तथैव उदात्तः तिष्ठति। अनुदात्तं पदमेकवर्जम् उदात्तादनुदात्तस्य स्वरितात् संहितायाम् अनुदात्तानाम् इति प्रचयः च अवगन्तव्यः। समीचीनं। सूत्रे अग्रिमः शब्दः अस्ति पक्व। पक्वशब्दे परतः उदाह्रियते भ्राष्ट्रपक्वः इति। सम्यक्। तत्र कथयति च भ्राष्ट्र इति ष्ट्रन्नन्तः। व्याख्याता कथयति ष्ट्रन्नन्त इति मस्जि गभिनबि हनि विशेषां वृद्धिश्चेति ष्ट्रन् औणादिकं सूत्रं। संयोगादिलोपः भ्रश्चरचिति षत्वं नित्वात् आद्युदात्तः नाम ष्ट्रन्नन्तः भ्राष्ट्रशब्दः इति कृत्वा नाम तत्र निदन्तत्वमस्य वर्तते इति कृत्वा इत्यादिनित्यमित्यनेन आद्युदात्तता अस्य भवति। एवं खलु। पक्वशब्दः परतः अस्ति एव, समासस्य इति अन्तोदात्तता प्राप्ता, परन्तु सप्तमे सिद्धशुष्कपक्व इत्यादि सूत्रेण प्रकृते पूर्वपदप्रकृतिस्वरः एव भवति। ततः शेषनिघातः, ततः उदात्तादनुदात्तस्य स्वरितः, स्वरितात् संहितायाम् अनुदात्तानाम् एते च विधयः अत्र प्रवर्तन्ते। बन्धशब्दः अन्तिमः शब्दः सूत्रे भवति। तत्र उदाह्रियते चक्रबन्धः। चक्रशब्दोऽन्तोदात्तः। अत्र व्याख्याता किमपि कथयति क्रियः को द्वे च इति कप्रत्ययान्तः प्रत्ययस्वरेण कितः इत्यनेन इत्यर्थः। अतः प्रकृते बन्धशब्दः परतः वर्तते। किमुक्तम् अन्तोदात्तता। चक्र इत्यत्र क्र इत्यत्र विद्यमानः अकारः उदात्तः, ततः अनुदात्तं पदमेकवर्जमिति शेषनिघातः, ततः उदात्तात् अनुदात्तस्य स्वरितः इति स्वरितविधानं, ततः स्वरितात् संहितायाम् अनुदात्तानाम् इत्यनेन शेषनिघातः भवति इति भावः। समीचीनम्। इमानि उदाहरणानि चक्रशब्दान्तो अस्तु। प्रत्युदाहरणम् उपस्थाप्यते, उच्यते अकालात् किं पूर्वाह्णसिद्धः इति इत्यस्ति। अकालात् कुतः उच्यते? तर्हि अत्र सिद्धशब्दः यद्यपि परतः वर्तते, तथापि पूर्वाह्ण इति शब्दः पूर्वं वर्तते। तथापि प्रकृते पूर्वपदप्रकृतिस्वरः न भवति, यतः कालवाचकः पूर्वाह्णशब्दः वर्तते इति कृत्वा समासस्य इत्यनेन अन्तोदात्तता एव भवति, ततः शेषनिघातः। सम्यक्। अग्रे कथयति कृत्स्वरेण बाधितः सप्तमी स्वरः प्रतिप्रसूयते इति। व्याख्याता तु अत्र किञ्चित् पाठभेदं पश्यति। सः किं कथयति था था घञ्ताज् वित्रकाणाम् इति कथयति। थाथादिस्वरेण बाधितः सप्तमी स्वर इति। मूले उक्तवान् कृतस्वरेण बाधितः सप्तमी स्वरः प्रतिप्रसूयते। कः अभिप्रायः? व्याख्यातारं पश्यामः। सिद्धशुष्कपक्वानां क्तान्तत्वात् बन्धस्य घञन्तत्वात् थाथादिस्वरेण तत्पुरुषे तुल्यार्थ इति पूर्वं पठितं खलु। इत्यादिना तत्पुरुषे तुल्यार्थ तृतीया सप्तम्युपमाना व्यया द्वितीया कृत्याः। एवं खलु।
कथयति इत्यादिना सप्तम्यन्तस्य यः प्रकृतिभावः सः परत्वात् बाधितः तेन पुनः विधीयते। नाम प्रकृतिधातुकताज्वितरकाणाम् इत्यनेन अन्तोदात्तता भवति। सा अन्तोदात्तता सप्तमीस्वरस्य अपवादभूता भवति। अस्याः अपवादसूत्रं प्रकृतिसूत्रं भवति किं? सप्तमी सिद्धशुष्कपक्वबन्धेष्वकालात्। अपवादस्यापि अपवादः यः भवति सः प्रतिप्रसवः इत्युच्यते। नाम पुनः सः एव विधिः तत्र प्राप्तः भवति इति भावः। व्याख्याता क्वचित् कृत्स्वरेण बाधितति पाठः, तत्र कृदन्तस्य यः स्वरः धातादिलक्षणस्तेन इत्यर्थः। नाम विषयः समानः एव अस्ति। पाठभेदः व्याख्यातुः पुरतः अपि आसीत्, अतः सः अपि कथयन्नस्ति। सम्यक् एवं खलु स्पष्टम् उक्तं, निर्भ्रान्ततया एव उक्तवान्। नाम पुनः पश्यन्तु, सिद्धशुष्कपक्वानां क्तान्तत्वात् बन्धस्य गह्यन्तत्वात् थाथादिस्वरेण तुल्य तत्पुरुषे तुल्यार्थ इत्यादिना सप्तम्यन्तस्य यः प्रकृतिभावः सः परत्वात् बाधितः खलु केन? थाथादिस्वरेण। तेन बाधितस्तेन पुनर्विधीयते। नाम प्रकृतिसूत्रेण पुनः विधीयमानः वर्तते इति। परन्तु तस्य सूत्रस्य तस्य स्थाने चारितार्थ्यमस्ति एव, अतः तद्व्यर्थमिति तु न शङ्कनीयं। प्रकृते प्रतिप्रसवः भवति इति भावः। सम्यक् इति एतावान् विशेषः एतत् सूत्रगतः भवति। अधुना अग्रिमं सूत्रं पठामः। अग्रे मूले वर्तते परिप्रत्यु, नाम व्याख्याता इङ्गितं करोति। परिप्रत्यु मूले पश्यामश्चेत् सूत्रं भवति परिप्रत्युपापा वर्ज्यमाना होरात्रावयवेषु इति भवति सूत्रं। सूत्रस्य पदच्छेदः द्रष्टव्यः। तत्र परिप्रत्युपापाः इति प्रथमाविभक्तेः बहुवचनान्तं भवति। वर्ज्यमाना होरात्रावयवेषु इति सप्तमीविभक्तेः बहुवचनान्तं भवति। प्रथमस्य पदस्य छेदमत्र पश्यामः। परिश्च प्रतिश्च उपश्च अपश्च परिप्रत्युपापाः। सम्यक्। द्वितीयस्य पदस्य विग्रहं पश्यामः। अहश्च रात्रिश्च अहोरात्रौ। अहोरात्रयोः अवयवाः अहोरात्रावयवाः। इतरेतरयोगद्वन्द्वगर्भषष्ठी तत्पुरुषः भवति। वर्ज्यमानञ्च अहोरात्रावयवाश्च। वर्ज्यमानाहोरात्रावयवाः तेषु वर्ज्यमानाहोरात्रावयवेषु। प्रकृते बहुव्रीहौ प्रकृत्या पूर्वपदम् इत्यतः प्रकृत्या पूर्वपदम् इति चानुवर्तते। सम्यक्। व्याख्याता किं कथयति इति पश्यामः। परिप्रत्युपापाः एवं पाठः स्यात् खलु। अतः पाठः भ्रष्टः इति भाति। न सम्यगेव अस्ति। नाम तत्र पृथक् पृथक्, नाम एतेन संहितया लिखितमस्ति, पृथक् पृथक् अपि वक्तुं शक्यते। नाम परिप्रति उप परिप्रत्युपापाः एवं खलु। परिप्रत्युपापाः परिप्रति उप अप परि उप अप इत्यपि योजनीयं। सत्यं नष्टः अस्ति, पाठः नष्टः अस्ति। अप इत्यपि योजनीयं। तत् पाप नास्ति, परन्तु उपाप एवं वर्तते। एते कथयति एते प्रकृत्या स्युः। एवं खलु। कदा प्रकृत्या भवन्ति उक्तं खलु। यदा वर्ज्यमानवाचकं पदम् अपि च अहोरात्रावयववाचकपदं परतः भवति तदा। तद् उदाहरणैः इतोपि परिस्फुटं भविष्यति। मूले सूत्रार्थः मूलेपि कृतः अस्ति, पश्यन्तु। एते नाम पर्यादयः प्रकृत्या स्युः इति तत्र अध्याहृत्य सूत्रार्थः अवगन्तव्यः। कदा? वर्ज्यमानवाचिनि अहोरात्रावयवाचिनि च उत्तरपदे। सम्यक् इति सूत्रस्य अर्थः भवति। उदाहरणानि पश्यामः।
तत्र परित्रिगर्तं वृष्टो देवः इत्यस्ति। वर्ज्यमानवाचिनि अहोरात्रवाचिनि च उत्तरपदे इति बुद्धौ स्थापनीयम्। परित्रिगर्तं व्याख्याता कथयति त्रिगर्तं वर्जयित्वा इत्यर्थः। अपपरिवर्जने इति कर्मप्रवचनीयसंज्ञा पञ्चम्यपाङ् परिभिः इति पञ्चमी, अपपरिबहिरञ्च वः पञ्चम्या इति अव्ययी भावः। सर्वापि व्यवस्था पूर्वं पठिता वर्तते। तर्हि वर्ज्यमानं किं वर्तते? त्रिगर्तं वर्तते। त्रिगर्तं वर्जयित्वा नाम यद् वर्ज्यमानं वर्तते तद् त्रिगर्तशब्दः वर्तते। अतः प्रकृते पूर्वपदप्रकृतिस्वरः भवति इति भावः। निपाताः आद्युदात्ताः इत्युक्तं खलु, अपि च अन्यदपि उक्तं खलु, तत्र उपसर्गाणां विषये अपि उक्तमासीत् खलु किञ्चित्। उपसर्गश्चाभिवर्जं भिटसूत्रेषु अभि इत्येतदेकं त्यक्त्वा अन्ये सर्वेपि उपसर्गाः आद्युदात्ताः भवन्ति इति भावः। सम्यक्। अतः परि इति आद्युदात्तः भवति। समासस्य इत्यनेन नन्तोदात्तता प्राप्ता, परन्तु प्रकृतसूत्रेण किं परिप्रत्युपापा वर्जमाना होरात्रावयवेषु इत्यनेन पूर्वपदप्रकृतिस्वरत्वं भवति। पकारात् परतः विद्यमानः अकारः उदात्तः भवति। ततः शेषनिघातः अनुदात्तं पदमेकवर्जम् इत्यनेन भवति। ततः रेफात् परतः विद्यमानः यः इकारः वर्तते सः उदात्तादनुदात्तस्य स्वरितः इत्यनेन स्वरितत्वं प्राप्नोति। ततः तत्र स्वरितासंहितायाम् अनुदात्तानाम् इत्यनेन एकश्रुतिः भवति इति भावः। वर्ज्यमानवाचके पदे परतः पूर्वपदप्रकृतिस्वरस्य इदम् उदाहरणं वर्तते पर्यादिषु। सम्यक्। परित्रिगर्तं वृष्टो देवः। त्रिगर्तदेशं विहाय अन्यत्र वृष्टः, तत्रैव न वृष्टः इति भावः। सम्यक्। इदानीं किमुक्तं ततः परं नाम प्रतिपूर्वाह्णम् इति निमित्तद्वयमस्ति खलु। वर्ज्यमानवाचिनि अहोरात्रावयववाचिनि च उत्तरपदे। सम्यक्। अतः तत्र अह्नः अवयववाचिनि उत्तरपदे परतः उदाहरणम् उच्यमानमस्ति। इदं किं? प्रतिपूर्वाह्णं। व्याख्याता कथयति अह्नः पूर्वभागः पूर्वाह्णः। अह्नो ह्नयेतेभ्यः इति अह्नादेशः अह्नोदन्तात् इति णत्वं पूर्वाह्णं प्रति एवं विग्रहः भवति। लक्षणेनाभिवृत्याभिमुख्येति अव्ययीभावः। तच्च पूर्वं पठितम् एव अस्ति अस्माभिः। अतः प्रकृते अपि तदेव उपसर्गश्चाभिवर्जम् इत्यनेन अभि इत्येतद् विहाय अन्येषां सर्वेषामपि आद्युदात्तता भवति। अतः प्रकृते अस्यापि प्रति इत्येतस्य आद्युदात्तता भवति। समासस्य इत्यनेन अन्तोदात्तता प्राप्ता, परन्तु प्रकृतसूत्रेण केन परिप्रत्युपापा वर्जमाना होरात्रावयवेषु इत्यनेन पूर्वपदप्रकृतिस्वरत्वमेव भवति। ततः शेषनिघातः, ततः उदात्तस्य स्वरितस्य उदात्तादनुदात्तस्य स्वरितः, स्वरितात् संहितायाम् अनुदात्तानाम् इत्यनेन प्रचयः अर्थात् एकश्रुतिः भवति इति एषा व्यवस्था अत्र अवगन्तव्या। सम्यक्। ततः अग्रिमं सूत्रं पठामः। उपपूर्वाह्णम् इति। सम्यक्। इदमपि तादृशमेव वर्तते। नाम अह्नः अवयववाची यः भवति शब्दः, तादृशे परतः उप इत्येतस्य, अयम् उप च परिप्रत्युपाप इत्येतेषु पठितः एव वर्तते, तस्य नाम शेषनिघातत्वस्य क्षन्तव्यः पूर्वपदप्रकृतित्वस्य इदम् उदाहरणं वर्तते। एतदुदाहरणादारभ्य अग्रे पुनः चर्चां करिष्यामः। अन्यानि अपि उदाहरणानि द्रष्टव्यानि सन्ति, दलकृत्यानि द्रष्टव्यानि सन्ति, विशिष्टाः सिद्धान्ताः यदि व्याख्यायां स्युः तेऽपि द्रष्टव्याः वर्तन्ते। अद्यतनपाठः अत्रैव
उपसंह्रियते मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ति च नैरूण्यैर्महर्षिभिर्हृदिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतराम्। एवञ्च तत्र समासस्वरप्रकरणस्यास्य अस्माकं क्रमे अयं षष्ठः पाठः सम्पन्नताङ्गतः। अग्रिमे पाठे पुनः उपस्थिताः भविष्यामः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।